అందరికీ నమస్కారం సాధనతో సంగీత శిఖరాలను అందుకోవడానికి సంగీత సాధనాంజలికి స్వాగతం పలుకుతోంది మీ గీతాంజలి ఈరోజు వీడియోలో మనం శ్రీ లహరిలో అరవై ఒకటో శ్లోకం నుంచి డెబ్బైయో శ్లోకం వరకు నేర్చుకోబోతున్నాం ఈ మధ్య మనం శివానంద లహరి వీడియోస్ పెట్టడంలో చాలా గ్యాప్ వచ్చింది చాలామంది చాలా మెసేజ్లు లహరి కంటిన్యూ చేయండి అని పెడుతున్నారు అయితే ఎక్కువ మంది చూస్తూ నేర్చుకుంటూ ఉంటే మేము కూడా ఇలాంటి వీడియోలు చేయడానికి మాకు మరింత ఉత్సాహంగా కూడా ఉంటుంది కాబట్టి మీరు నేర్చుకోవడం మాత్రమే కాకుండా ప్రతి ఒక్కరికి కూడా ఇలాంటి స్తోత్రాలు ఇవన్నీ కూడా నేర్చుకోవడానికి మన వీడియోస్ని ఈ పాటలు భక్తి సంపద స్తోత్రాలు ఇష్టం ఉన్న ప్రతి ఒక్కరికి కూడా మన వీడియోస్ని మీరు షేర్ చేయండి ఇక ఈరోజు మనం ఈ శివానందలహరిలో పది శ్లోకాలను నేర్చుకుందాం അറവൈ ഒക്കോകം അജ ബീജ നിരയസ്കോപലം സന്തതിരയസ്കോല സൂചി സൂചി സീ സാധ്യഭു लताक्षितिरुहं लताक्षितिरुहं सिन्धुः सिन्धुः सरिद्वल्लभम् सरिद्वल्लभं प्राप्नोतिह प्राप्नोतिह यथा तथा यथा तथा पशुपतेः पशुपतेः पादारविन्द न्द द्वयं द्वयं चेतो वृत्तिरुपेत्य चेतो वृत्तिरुपेत्य तिष्ठति सदा तिष्ठति सदा सा भक्तिरित्युच्यते सा भक्तिरित्युच्यते अङ्कोलं निजबीज अङ्कोलं निजवी सन्तति रयस्कान्तोपलं सन्तति सूचिका सूचिका साध्वीनैजविभुं साध्वीनैजविभुं लताक्षितिरुहं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् रिद्वल्लभम् प्राप्नोति ह यथा तथा प्राप्नोती ह यथा तथा पशुपतेः पादारविन्दद्वयम् पशुपतेः पादारविन्दद्वयम् चेतो

ीनैजविभुं लताक्षितिरुहम् सिन्धुः सरिद्वल्लभम् प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य सदा सा भक्तिरित्युच्यते अरवै श्लोकम् आनन्दाश्रुभिरातनोति आनन्दाश्रुभिरातनोति पुलकम् उलकं नैर्मल्यतश्चादनम् नैर्मल्यतश्चादनं वाचाशङ्ख वाचाशङ्ख वाचा मुखस् ितैश्च मुखस्थितैश्च जठरापूर्तिं जठरापूर्ति चरित्रामृतैः चरित्रामृतैः रुद्राक्षैर्भसितेन रुद्राक्षैर्भसितेन देव देव वपुषो रक्षा वपुषो रक्षा भवद्भाव भवद्भावना पर्यङ्के पर्यङ्के विनिवेश्य विनिवेश्य भक्तिजननी भक्तिजननी भक्तार्भकम् भक्तार्भकम् रक्षति रक्षति आनन्दाश्रुभिरातनोति नन्दाश्रुभिरातनो पुलकं नैर्मल्यतश्चादनम् पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखस् स्थितैश्च वाचा शङ्खमुखस्थितैश्च जठरापूर्तिं चरित्रामृतैः जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देव रुद्राक्षैर्भसितेन देव वपुषो रक्षाम् पुषो रक्ष भवद्भावना पर्यङ्के भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति भक्तार्भकं रक्षति कलपि पाडि आनन्दाश्रुभिरातनोतिपुलकं नैर्मल्यतश्छादनं वाचा शङ्खमुखस्थितैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देव वपुषो रक्षा भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति അറവൈ മൂടവ ശ്ലോകം മാർഗാവർത്ത പദുക്ക പശുപത്തെ പശുപത്തെ കൂർയേ കൂർയ ഗണ്ഡൂനിഷേചനം ഗണ്ഡൂഷംബുനിഷേചനം പുരരിപോ दिव्याभिषेकायते दिव्याभिषेकायते किञ्चिद् भक्षित किञ्चिद् भक्षित मांसशेषकबम् मांसशेषकबम् नव्योपहारायते नव्योपहारायते भक्तिः किं न बक... किं न करोत्यहो करोत्यहो वनचरो वनचरो भक्तावतं सायते भक्तावतं सायते मार्गावर्तितपादुका ुका पशुपते रङ्गस्य कूर्चायते पशुपते रङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोः ण्डूशाम्बुनिषेचनं दिव्याभिषेकायते दिव्याभिषेकायते किञ्चिद् भक्षित मां सशेषकबलम् किञ्चित् भक्षित मांसशेषकवण नव्योपहारायते नव्योपहारायते भक्तिः किं न करोत्यहो वनचरो भक्तिः किं न करोत्यहो वनचरो भक्तावतमसायते भक्तावतमसायते ई 63వ శ్లోకాన్ని కలి పాడుదాం మార్గావర్widetildeపాదुका अश्वపతే రంగస్య కూర్చాయతే గండో శాంభునిశేచనం పురరిపోః दिव्याभिषेकாயతే किञ्चित् भक्षित मांसशेषकबं नव्योपहारायते भक्तिः किं न करोत्यहो वनचरो भक्तावतं सायते अरवै नगो श्लोकम् वक्षस्ताडनमन्तकस्य वक्षस्ताडनमन्तकस्य कठिनापस्मार कठिनापस्मार सम्मर्दनं सम्मर्दन भूभृत् पर्यटनं भूभृत् पर्यटन न मत्सुर शिरः कोटिर सङ्घर्षणम् सङ्घर्षणं कर्मेदम् कर्मेद मृदुलस्य मृदुलस्य तावकपद तावकपद द्वन्द्वस्य द्वन्द्वस्य गौरीपते गौरीपते मच्चेतो मच्चेतो मणिपा पादुका विहरणम् विहरणं शम्भो शम्भो सदाङ्गी कुरु वक्षस्ताडनमन्तकस्य वक्षस्ताडनमन्तकस्य कठिनापस्मार सम्मर्दनम् कठिनापस्मार सम्मर्दनं न मत्सुर पर्यटनं नाम शिरःकोटीरसङ्घर्षणम् शिरःकोटीरसङ्घर्षणम् कर्मेदं मृदुलस्य कर्मेदं मृदुलस्य तावकपद द्वन्द्वस्य तावकपदद्वन्द्वस्य गौरीपते गौरीपते मच्चेतो मणिपादुका मच्चेतो मणिपादुका शम्भो सदाङ्गी कुरु शम्भो सदाङ्गी कुरु वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृत्पर्यटनं न मत्सुर शिरः कोटिरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते

निर्जरा कोटिरोज्ज्वल कोटीरो कोटी रत्नदीपकलिका रत्नदीपकलिका नीराजनं नीराजनं कुर्वते कुर्वते दृष्ट्वा दृष्ट्वा मुक्ति वधूस्तनोति वधुस्तनोति निभृताश्लेषम् निभृताश्लेष भवानीपते भवानीपते यच्चेतस्तव यच्चेतस्व पादपद्मभजनं पादपद्मभजनं तस्येह तस्येह किम् किं दुर्लभम् किं दुर्लभम् वक्षस्ताडनशङ्कया वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते नीराजनं कुर्वते दृष्ट्वा क्ति दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषम् भवानी पते भवानीपते यच्चेतस्तव पादपद्मभजनम् यच्चेतस्तव पादपद्मभजनम् तस्येह किं दुर्लभम् तस्य वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वल रत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा वधूस्तनोति निभृताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् अरवै अरवश्लोकं क्रीडार्थं क्रीडार्थं सृजसि सृजसि प्रपञ्चमखिलम् प्रपञ्चमखिलं क्रीडामृगास्ते क्रीडामृगास्ते जनाः जनाः यत्कर्माचरितं यत्कर्माचरितं मया च मया च भवतः प्रीत्यै भवतः प्रीत्यै भवत् त्येव तत् भवत्येव तत् शम्भो शम्भो स्वस्य स्वस्य कुतूहलस्य कुतूहलस्य करणं, करणं।, करणं। मच्चेष्टितं मच्चेष्टितम् चेष्टितं निश्चितं निश्चितं तस्मान् मामक तस्मान् मामक रक्षणं रक्षणं पशुपते पशुपते कर्तव्यमेव कर्तव्यमेव त्वया त्वया क्रीडार्थं सृजसि क्रीडार्थं सृजसि प्रपञ्चमखिलम् प्रपञ्चमखिलम् क्रीडा मृगास्ते क्रीडा जनाः क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च यत्कर्माचरितं मया च भवतः प्रीत्यै भवत् त्येव तत् भवतः प्रीत्यै भवत्येवदत् स्वस्य कुतूहलस्य शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितम् निश्चितम् करणम् मच्चेष्टितम् निश्चितं, निश्चितं। तस्मान् मामकरक्षणम् तस्मात् पशुपते पशुपते कर्तव्यमेव त्वया कर्तव्यमेव त्वया क्रीडार्धं सृजसि प्रपञ्चमखिलं क्रीडा मृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव अरव श्लोक बहुविध बहुविध पिताष पिताष परितोष, परितोष, भाष्पूरस्फुट पुलकांकित चारु चारु भोग भूमि भोगभूमिं गभोमि क्षिरपद क्षिरपद फलकाङ्क्षी फलकाङ्क्षी सेव्यमानां सेव्यमाना परमसदाशिव सदा शिव परम भावनां भावनां प्रपद्ये प्रप बहुविध परितोष बहुविध परितोष भाष्पूरस्फुट भाष्पपूरस्फुट पुलकाङ्कितचारु पुलकाङ्कितचारु चारु भोगभूमिं भोगभूमिं चिरपद चिरपदपदकां सेव्यमानां सेव्यमाना परम सदा शिव परमसदा शिव भावनां प्रपत्ये भावनां। बहुविधपरितोष परितोषभाष्पपूरस्फुटफुलकाङ्कितचारु भोगभूमिं चिरपद सेव्यमानाम् सेव्यमानां प्रपद्ये अरवै एमिदव श्लोकम् अमितमुदमृतम् ृत मुहूर्दुहन्ति मुहूर्दुहन्ति विमल भवत् पद विमल भवत्पद वसन्ति गोष्ठमा सदय पशुपते सदय पशुपते, पशुपते। सुपुण्यपाका सुपुण्यपाका मम परिपालय मम परिपालय भक्तिधेनुमेका ु मेरा अमित मुदमृतम् अमित मुदमृतं मुहूर्दुहन्ति न्ति विमलभवत्पद विमलभवत्पद गोष्ठमावसन्ति गोष्ठमा वसन्ति सदय पशुपते सदय पशुपते सुपुण्यपाकां सुपुण्यपाका मम परिपालय मम परिपालय भक्तिधेनुमेका भक्तिधेनुमेका अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाका मम परिपालय भक्तिधेनुमेका अरव श्लोकम् जडता जडता अशुता पशुता कलङ्किता कलङ्किता कुटिलचरत्वं कुटिलचरत्वं च नास्ति च नास्ति मयिदेवा मयिदेवा अस्ति यदि अस्ति यदि राजमौळे राजमौळे भवदाभरणस्य भवदाभरणस्य नास्मि किम् नास्मि किम् पात्रम् जडता पशुता कलङ्किता जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयिदेवा कुटिलचरत्वं च नास्ति अस्ति यदि राजमौळे अस्ति यदि राजमौळे भवदा भरणस्य नास्मि किं पात्रम् भवदाभरणस्य नास्मि किं पात्रम् जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देवा अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम् इके डब्भयो श्लोकम् अर्हसि अरहसि रहसि रहसि स्वतन्त्रबुद्ध्या स्वतन्त्रबुद्ध्या वरिवसितुं वरिवसितुं सुलभः प्रसन्नमूर्तिः प्रसन्नमूर्तिः अगणित प्रसन्नमूर्ति अगणित फलदायकः फलदायक प्रभुर्मे प्रभुर्मे जगदधिको जगदधिको हृदि हृदि राजशेखरोऽस्ति ोऽस्ति अरहसि रहसि अरहसि रहसि स्वतन्त्रबुद्ध्या स्वतन्त्रबुद्ध्या परिवसितुं सुलभः परिवसितुं सुलभ प्रसन्नमूर्तिः प्रसन्नमूर्तिः अगणितफलदायकः णितफलदायक प्रभुर्मे प्रभुर्मे जगदधिको हृदि जगदधिको हृदि राजशेखरोऽस्ति राजशेखरोऽस्ति अर्हसि राजशे रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः

ఈ శ్లోకాలు చాలా కష్టంగా క్లిష్టంగా ఉంటాయి కాబట్టి మనకి పాడుకుంటున్నంతసేపు వింటున్నంతసేపు మనకి అమ్మో ఇది చాలా కష్టంగా ఉంది ఇది మనకి రాదేమో అన్నట్లు భావన కలుగుతుంది అంటే మళ్ళీ మళ్ళీ పాడాలి అనిపించే భావన ఇలాంటి కష్టమైనవి పాడుతున్నప్పుడు కలగదు కానీ ఇక్కడ మనం గమనించాల్సింది ఏమిటంటే ఆది వారు రచించినటువంటి ఈ శివానంద లహరి దీని భావం తెలుసుకోకుండా కేవలం ఈ శ్లోకాలను పలికినా కూడా మనకి ఒక చెప్పలేని అనిర్వచనీయమైన గొప్ప శక్తిని కలిగి గే సామర్థ్యం కలిగిన శక్తివంతమైన స్తోత్రాలు అందుకే వీటిని మీరు అలా చదువుతూ చదువుతూ ఉంటే కొద్ది రోజులకి వీటి శక్తి ఏమిటో వీటి మహిమాన్వితమైన ఈ శ్లోకాల వెనుక ఉన్నటువంటి ఆ రహస్యం ఏమిటో మనం అనుభవంలోనే తెలుసుకోగలుగుతాం కాబట్టి మీకు రానట్లు అనిపించినా మీకు అంత ఆసక్తికరంగా అనిపించకపోయినా కూడా వీటిని ప్రతిరోజు చదవడానికి వీలైనప్పుడల్లా ఈ వీడియోతో పాటు నేర్చుకోవడానికి ప్రయత్నించండి ఇక మీ అందరికీ తెలుసు కదా ఇలాంటి వీడియోస్ మీకు మరిన్ని కావాలి అంటే మన సంగీత ంజలి ఛానల్ని అలాగే సింగ్ విత్ గీతాంజలి ఛానల్ని సంగీతం పాటలు భక్తి సంపద అంటే ఇష్టం ఉన్న ప్రతి ఒక్కరికి కూడా షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్లైకాన్ని క్లిక్ చేయండి తర్వాత వీడియోలో మరొక మంచి అంశంతో మళ్ళీ తిరిగి కలుసుకుందాం